भो सुधे श्रोतारः विनया वनतोयम् पुनीतः प्रणमति सर्वान्। अद्य तनीयायाम् संस्कृत साप्ताहिकीति आकाशवाण्याः पत्रिकायाम् उद्घोषकत्वेन भवताम् भवतीनाम् च हार्दम् स्वागतम् विहरति पुनीत त्रिपाठी। भवन्तः जानन्त्येव कस्यापि शुभकार्यस्य शुभारम्भः भारतीय संस्कृतौ मंगलाचरणेन एव जायते। अहमपि सुमधुर कंठवतीं झोपाख्यां निधिं समाह्वयामि यत् सा अस्माकं श्रोत्री सम्मुखा भूय मंगलाचरणत्वेन एकस्य शुभासित श्लोकस्य वाचनं कुर्यादिति। केयूराणि न भूषयन्ति पुरुषम्, हारा न चन्द्रोज्ज्वला, न स्नानं न विलेपनं न कुसुमं, नालंकृता मूर्धजा, वाणी का समलंकरोति पुरुषम्, या संस्कृता धार्यते, क्षीयन्ते खलु भूषणानि सततम्, वाग्भूषणम् भूषणम्। अर्थात कंगन से मनुष्य की शोभा नहीं बढ़ती, ना ही चंद्रमा की तरह चमकते हार से मनुष्य की शोभा बढ़ती है। सुगंधित जल से स्नान करने से भी मनुष्य की देह सुगंधित नहीं होती, और ना ही देह पर सुगंधित उपटन लगाने से मनुष्य देह में चमक भरी शोभा आती है। फूलों से सजे बाल भी मनुष्य की शोभा को नहीं बढ़ाते। मनुष्य की वास्तविक शोभा केवल सुसंस्कृत और मधुर वाणी से ही बढ़ती है। धन्यवाद। धन्यवाद निधि। भवत्या अतीव सुमधुरम शिक्षा प्रदंच श्लोकमिदं श्रावितम्। आगच्छन्तु प्रियाः श्रोतारः, संप्रति आगच्छन्ति अस्ति आसप्ताहम् घटित वार्ताः समाकलय्य सुषमा शर्मा महोदया। प्रधानमन्त्रिणा नरेन्द्र मोदिना देहरादूने उत्तराखण्ड वैश्विक निवेशक सम्मेलनम् समुद्घाटितम्। मिजोरम प्रदेशे जोरम पीपल्स मूवमेंट दलस्य नेता ललतू होमा मुख्यमंत्री शपथविधा अंगीकृतवान्। भारतीय रिजर्व बैंकेन द्विमासिक मौद्रिक नीति समुद्घोषितास्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना नवदिल्ल्याः रक्तदुर्गे प्रथम भारतीय कला वास्तुकला चित्रकलायाः द्विवार्षिक महोत्सवः समुद्घाटितः। संयुक्त राष्ट्र बाल कोष सहयोग संघटनम् पर्यावरण वन ऋतु परिवर्तन मन्त्रालयस्य सहयोगेन दुबई नगरे कोप 28 सम्मेलने ग्रीन राइजिंग इति पदाक्षेपस्य शुभारम्भम् विधास्यति। विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण नवदिल्ल्यां रवांडा देशीय विदेशमन्त्रिणा विसेंट बिरुता वर्येण समं मेलनं विहितम्। डॉक्टर सुषमा शर्मा महोदयायै धन्यवादान्। आहूयते मया मम सहकर्मिणी सुश्री निधि तिवारी, सा ज्ञान विज्ञान प्रभागेस्मिन् श्रीमतः डॉक्टर प्रवेश व्यास वर्यस्य साक्षात्कारं प्रस्तोष्यति। विस्तरेण च ज्ञास्यामो वयम् कोस्ति श्रीमान् व्यासः, किञ्च वदति संस्कृतस्य प्रचार प्रसार विषये इति। तस्यैव प्रियाः श्रोतारः, अद्य अस्माभिः सह आकाशवाण्याम् समुपस्थिताः सन्ति श्री लालबहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य वास्तुशास्त्र विभागस्य सहप्राध्यापकाः, ज्योतिषाचार्याः, वास्तुशास्त्र विद्वांसः, संस्कृत भूषण पुरस्कारेण सम्मानिताः च डॉक्टर प्रवेश व्यास महोदयाः। नमस्काराः महोदयाः, सुस्वागतमस्ति अत्र भवताम्। नमो नमः, धन्यवादः। महोदय, मम प्रथमः प्रश्नो अयं वर्तते यत्
साम्प्रतिके समये वास्तुशास्त्र विषयस्य किं वैशिष्ट्यं किं आधुनिक समये जनाः अस्य शास्त्रस्य प्रयोगः कुर्वन्ति कृपया ज्ञापयन्तु। बहु सम्यक् प्रश्न भवतीभिः कृतमस्ति। वास्तुशास्त्रस्य वैशिष्ट्यं न केवलं आधुनिक समये वर्तते अपि तु प्राचीन कालादेव अस्य वैशिष्ट्यं सम्पूर्ण विश्वे आसीत्। यदि वयं पश्यामः आङ्ग्लीयजनानां प्रभावात् पूर्वं यत्किमपि भारते निर्मितम् आसीत् तत्सर्वं वास्तुशास्त्राधारेणैव आसीत्। ततः पूर्वम् आर्किटेक्चर् न आसीत्। आर्किटेक्चर् वास्तुशास्त्रयोर्मध्ये एकः विशेषः भेदः वर्तते। आधुनिक वास्तुकला अथवा आर्किटेक्चर केवलं भौतिक पदार्थानामेव चिन्तनं करोति, परन्तु अस्माकं वास्तुशास्त्रं तु मनुष्यस्य आन्तरिक सौख्यस्य आनन्दस्य चिन्तनमपि करोति। तस्य मानसिकं स्वास्थ्यं सम्यक् स्यात्, आत्मिकं स्वास्थ्यं सम्यक् स्यात् इत्यस्यापि चिन्तनं करोति। अत एव वास्तुशास्त्रस्य इदानीमपि बहु वैशिष्ट्यं वर्तते। आङ्ग्लीयवास्तुकला द्वारा निर्मितभवनानां कारणेन इदानीं बहवः समस्याः उत्पन्नाः सन्ति। यत् प्रदूषणम् अस्माभिः सर्वत्र दृश्यते, यासां सामग्रीणां प्रयोगः कृत्वा तैः निर्माणं क्रियते तेन पर्यावरणस्य महती हानिः जायमाना वर्तते। परन्तु पश्यतु, यथा इदानीं प्रदूषणं वर्तते, सर्वत्र व्याप्तं वर्तते, तथा प्राचीनकाले न आसीत्। परन्तु भवनानां निर्माणं प्राचीनकालेऽपि आसीत्, नगराणां निर्माणं प्राचीनकालेऽपि आसीत्, सत्यम्, प्रासादानां निर्माणं देवालयानां निर्माणं प्राचीनकालेऽपि आसीत्, परन्तु तत्सर्वं वास्तुशास्त्राधारेणैव आसीत्। तत्र प्रकृत्याः चिन्तनं सर्वप्रथमं क्रियते स्म। अतः इदानीं तु वास्तुशास्त्राधारेण निर्माणस्य महती आवश्यकता वर्तते एव। अपि च वास्तुशास्त्रं केवलं मनुष्यस्य भौतिकसुखानां चिन्तनं करोति अपि तु भवने तस्य निवासेन तस्य आन्तरिकं सुखमपि स्यात् तस्यापि चिन्तनं करोति। सम्पूर्णं विश्वं पञ्चमहाभूतात्मकं वर्तते। अस्माकं शरीरमपि पञ्चमहाभूतैः एव निर्मितं वर्तते। यदि प्राकृतिकपञ्चभूतानाम् अस्माकं पञ्चभूतैः सह सामञ्जस्यं विनिर्मीयते चेत् सम्पूर्णजीवनम् अस्माकं सामञ्जस्ययुक्तं भविष्यति। सुख समृद्धि उन्नति स्वास्थ्य आदीनां प्राप्तिः भवितुं शक्यते। अतः इदानीमपि जनाः वास्तुशास्त्र आधारेणैव भवनस्य निर्माणे उत्सुकाः सन्ति, यतो हि ते पश्यन्ति यत् यदि भवनस्य निर्माणं वास्तुशास्त्रस्य नियमानाम् अनुसारेण क्रियते चेत् तस्मिन् ये जनाः वसन्ति तेषां स्वास्थ्यं, तेषां समृद्धिः, तेषां सुखं च अधिकं भवति। अतः अस्य शास्त्रस्य प्रचारस्य आधुनिककाले तु बहु अधिकं दरीदृश्यते। अस्तु आचार्य, मया अवलोकितं यत् भवन्तः वास्तुशास्त्रदृष्ट्या मनोरोगविमर्शः इत्यस्मिन् विषये अपि स्वकीयं शोधपत्रं प्रस्तुतवन्तः। किमपि प्रतिपादयन्तु एतस्य विषयस्य उपरि। ये रोगाः भवन्ति, विशेषेण आधुनिकवैज्ञानिकाः अपि वदन्ति, अस्माकम् आयुर्वेदग्रन्थेषु अपि निर्दिष्टं यत् 90% रोगाः तु मानसिकाः एव भवन्ति। सत्यम्। मनसः साक्षात् सम्बन्धः मनुष्यस्य पर्यावरणेन सह भवति। यदि कश्चित् जनः सुष्ठु पर्यावरणे निवसति तदानीं तस्य मनसः स्थितिः अपि बहु समीचीना भवति। यदि कश्चित् जनः दुर्गन्धयुक्तवातावरणे निवसति, अवकरयुक्तवातावरणे निवसति, कोलाहलयुक्तवातावरणे निवसति तदानीं तस्य मानसिकं स्वास्थ्यं, शारीरिकं स्वास्थ्यमपि विपरीतं भवति। अतः वास्तुशास्त्रं न केवलं मनोरोगाणां शमनार्थं निवारणार्थम् अपि तु शारीरिकरोगाणां शमनार्थमपि प्रयोक्तुं शक्यते। यदि कस्यचित् मनुष्यस्य सम्पूर्णं वातावरणं सुगन्धियुक्तं, स्वच्छं, प्राकृतिक वनस्पतिभिः युक्तं क्रियते चेत् तस्य मनसः अपि आनुकूल्यं भवति, मानसिकं तस्य स्वास्थ्यमपि सम्यक् भवति। एतदेव मुख्यसिद्धान्तमधिकृत्य वास्तुशास्त्रं कार्यं करोति यत् भवने अधिकाधिकं रिक्तस्थानं भवेत्, भवनं स्वच्छं भवेत्, वातायनस्य सम्यक् व्यवस्था भवेत्, सूर्यस्य प्रकाशः सम्यक् आपतेत्, प्रातःकालिक सूर्यस्य किरणाः गृहे प्रविष्टाः भवेयुः। एतेषाम् आधारेण मानसिकं स्वास्थ्यमपि सम्यक् कर्तुं शक्यते। अतः वास्तुशास्त्रं मनोरोगाणां शमनार्थमपि प्रयोक्तुं शक्यते।
साधु उक्तं भवता। माननीय आचार्य, यथा वयं जानीमः यत् अधुना वैश्विक जगति विभिन्न प्रकारकाणाम् आपदः उद्भूताः भवन्ति, जनाः व्याकुलाः भवन्ति, प्रशासनं ऋतुविभागः चापि यथासमये पूर्वानुमान आधारे जनान् सञ्चेतयतः। किं प्राचीनकाले उत वा ज्योतिषशास्त्रे एतदर्थं किमपि आपदां पूर्वानुमानस्य रहस्योद्घाटनम् अस्ति चेत् प्रकाशयतु तर्हि। सम्पूर्णविश्वे यदि वयं पश्यामः, एतादृशं किमपि विज्ञानं नास्ति यस्मिन् पूर्वानुमानं कर्तुं शक्यते। ते मौसम विभागस्य वैज्ञानिकाः भवन्ति, ते बहु प्रयासं कुर्वन्ति यत् आपदां पूर्वानुमानं भवेत्, परन्तु इदानीं पर्यन्तमपि तादृशाः विधयः न सन्ति यैः सम्यक् रूपेण आपदां पूर्वानुमानं कर्तुं शक्यते। परन्तु ज्योतिषशास्त्रे यदि वयं पश्यामः, बहवः ग्रन्थाः सन्ति ज्योतिषशास्त्रस्य, त्रयः स्कन्धाः भवन्ति। प्रथमः सिद्धान्तस्कन्धः, द्वितीयः होरास्कन्धः, तृतीयः संहितास्कन्धः। सम्पूर्णसंहितास्कन्धः समष्टिगत पूर्वानुमानार्थमेव निर्मितं वर्तते। तत्र आपदां पूर्वानुमानस्य बहवः विधयः निर्दिष्टाः सन्ति, यथा ग्रहाणां चारं दृष्ट्वा, ग्रहाणां वर्णपरिवर्तनं दृष्ट्वा, ग्रहाणां परस्परयुद्धानि दृष्ट्वा, तथा च वातावरणे यानि कानि परिवर्तनानि भवन्ति तान् दृष्ट्वा आपदां पूर्वानुमानं कर्तुं शक्यते। यथा एकम् उदाहरणम् अहं वदामि। इदानीं बहु वर्षपूर्वं कोविड् महामारी आगता आसीत्, तत्सन्दर्भे जनाः वदन्ति यत् अस्य पूर्वानुमानं न जातं। परन्तु यदि वयं पश्यामः, पञ्चाङ्गेषु, विविध पञ्चाङ्गेषु एतत् साक्षात् निर्दिष्टमासीत्, यदि बृहस्पतेः एकस्मिन् वर्षे त्रिषु राशिषु संस्पर्शः भवति अथवा एकस्मिन्नेव मासे ग्रहणद्वयं भवति, तत्रापि पञ्चग्रहाणां योगे ग्रहणं भवति चेत् जगति आपदाम् उत्पत्तिर्भवति इति साक्षात् निर्दिष्टम् आसीत्। अस्तु अस्तु, एवं तत् उत्पन्नमपि अभवत्। परन्तु तस्मिन् विषये अधिकस्य शोधस्य इदानीमपि आवश्यकता वर्तते। तु आपदां पूर्वानुमानं कर्तुं शक्यते। एतत् संहिताग्रन्थेषु साक्षात् एवमपि निर्दिष्टं यत् यस्मिन् ग्रामे नगरे वा संहिता ज्योतिषस्य ज्ञाता न भवति तस्य सांवत्सरिक इति संज्ञा भवति, तस्मिन् नगरे न वस्तव्यः, न असांवत्सरिके देशे वस्तव्यं भूतिमिच्छता इति बृहत्संहितायाम् आचार्यवराहमिहिरेण निर्दिष्टम्। अतः बहुकालात् पूर्वं, प्राचीनकालादेव भारते आपदां पूर्वानुमानस्य प्रयासं देवज्ञाः कुर्वन्ति स्म। शोभनम्। महोदय, आधुनिकसमये ज्योतिषशास्त्रस्य का प्रामाणिकता दरीदृश्यते? कृपया स्वीयविचारं प्रकटयन्तु अस्मिन् प्रसङ्गे। यानि शास्त्राणि सन्ति तेषु ज्योतिषशास्त्रम् एव प्रत्यक्षशास्त्ररूपेण निर्दिष्टं वर्तते, यतोहि ज्योतिषशास्त्राधारेणैव ग्रहाणां गणना क्रियते। यदि वयं पश्यामः, आकाशे ये ग्रहपिण्डाः भवन्ति तेषां सततचलनं भवति, सूर्यस्य परितः परिभ्रमणं कुर्वन्ति, पृथ्वी स्वस्मिन् अक्षेऽपि भ्रमणं करोति, कक्षेऽपि भ्रमणं करोति, तदानीं तेषां स्थितीनां गणना कर्तुं सर्वेषां गणितनियमानाम् आवश्यकता भवति। त्रिकोणगणितं भवतु, बीजगणितं भवतु, रेखागणितं भवतु, सर्वेषां गणनानाम् आवश्यकता भवति। तेषां गणनानाम् आधारः ज्योतिषशास्त्रमेव वर्तते। तु किमर्थं ते तादृशी गणना कुर्वन्ति स्म? यतोहि तेषां ग्रहाणां प्रभावः पृथिव्याः उपरि सर्वदा भवति इति ते ज्ञातवन्तः। स्वकीय योगदृष्ट्या ते एतत् ज्ञातवन्तः। इदानीमपि दृश्यते यत् जन्मकुण्डल्यां ग्रहाणां स्थितिं दृष्ट्वा बहवः देवज्ञाः एतादृशाः सन्ति ये साक्षात् सम्यक् रूपेण तस्य सम्पूर्णजीवनस्य प्रतिपादनं कुर्वन्ति। यदि एतादृशी स्थितिः न स्यात् चेत् अस्य शास्त्रस्य तथा प्रचारः न स्यात्। यदि न केवलं भारते अपि तु इदानीं विदेशेषु अपि, अमेरिकादेशे पश्यतु, सहस्रशः ज्योतिष्काः कार्यं कुर्वन्तः सन्ति। एतत् प्रमाणयति यत् एतत् शास्त्रं कार्यं करोति। ग्रहाणां प्रभावः न केवलं पृथिव्याः मनुष्येषु भवति अपि तु वृक्षेषु, पादपेषु, जन्तुषु, प्राणिषु अपि भवति। बहूनि शोधकार्याणि जातानि सन्ति विविधविश्वविद्यालयेषु यत् यदा कदापि पूर्णिमायाः चन्द्रः भवति तदानीं मानसिकरोगाणाम् उत्पत्ति अधिका भवति, विविधपादपेषु परिवर्तनं भवति,
संपूर्ण समुद्रस्य ज्वारः आगच्छति। तो यथा चंद्रस्य प्रभावः जलस्य उपरि भवति तथैव अन्येषां ग्रहाणामपि विविध वस्तुषु प्रभावः भवति। एतत् सम्यक् रूपेण वैज्ञानिकरीत्या सिद्धं कर्तुं शक्यते। शोभनम् महोदयाः, आकाशवाण्याम् एतस्मै विशेष संवादाय भवद्भ्यः धन्यवादाः। अस्माकं श्रोतृजनेभ्यः किमपि कथयन्तु। एषा या प्रक्रिया आकाशवाणी द्वारा आरब्धा वर्तते, संस्कृतस्य साप्ताहिकी, तत्र प्रमुख विषयाणाम् उपरि चर्चा भवति, विदुषाम् आवाहनं भवति। एतेन संस्कृतस्य सम्पूर्ण भारते, न केवलं भारते अपि तु सम्पूर्ण विश्वे प्रचारः प्रसारः भवति। संस्कृतस्य प्रसारार्थम् एतादृशस्य प्रयासस्य कृते अहं बहु साधुवादान् प्रकटयामि, धन्यवादाञ्च समर्पयामि इत्येव उक्त्वा विरमामि। नमो नमः। सम्प्रति समाहूयते श्री पुरुषोत्तम शर्मा, यो हि संस्कृत जगति कुत्र कुत्र किं किञ्च अभवत् भविष्यति भवन्नस्तीति सूचना दानाय प्रभागस्यास्य नाम अस्ति संस्कृत दिगदर्शनम्। दिसंबर मासस्य पंचमे दिने श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमः दीक्षांत समारोहः आयोजितः। समारोहस्य मुख्यातिथिः राष्ट्रपतिः द्रौपदी मुर्मुः अवर्तत। दिसंबर मासस्य सप्तमे अष्टमे च दिने द्विदिवसीया राष्ट्रिया संगोष्ठी आयोजिता। संस्कृतिः साहित्यं चेति विषयाधारिता एषा संगोष्ठी दीनदयालोपाध्याय गोरखपुर विश्वविद्यालये अभवत्। दिसंबर मासस्य पंचमे दिने कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य संस्थापकस्य कामेश्वर सिंहस्य सप्तदशोत्तरैकशततमी जयन्ती आमानिता, यत्र विविधाः कार्यक्रमाः आयोजिताः। बहुत्तमं पुरुषोत्तम महोदय, साधुवादाश्च भवते। प्रियाः ज्ञानगरिष्ठाः श्रोतारः, भवन्तः तु जानन्ति एव यत् भारतीय संस्कृतौ उच्यते यत् मधुरेण समापयेदिति। तदर्थम् आवाहयामि बेतालोपाख्यां मुदिताम्। सा अत्रागत्य शुद्धोच्चारण पूर्वकं श्रावयति द्वित्राणि भिन्न भाषिक वाक्यानि, येन सुसिद्धं गच्छेत। अस्माकीनाम् एषा अद्यतनीया श्रावणात्मिका संस्कृत पत्रिका एकं भारतं श्रेष्ठं भारतं इति वर्गान्तरम्। प्रथमं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथम ग्रंथः कः अस्ति? पहला वाक्य है, संस्कृत व्याकरण का प्रथम ग्रंथ किसे माना गया है? मैथिली में संस्कृत व्याकरण केर पहिल ग्रंथ ककरा मानल गेल अछि? द्वितीयं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथमः ग्रंथः अष्टाध्यायी अस्ति। दूसरा वाक्य है, अष्टाध्यायी संस्कृत व्याकरण का प्रथम ग्रंथ है? मैथिली में अष्टाध्यायी संस्कृत व्याकरण केर पहिल ग्रंथ अछि? तृतीयं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां कः कृतवान्? तीसरा वाक्य है, अष्टाध्यायी की रचना किसने की? मैथिली में अष्टाध्यायी का रचना के कयलनि? चतुर्थं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां महर्षिः पाणिनिः कृतवान्। चौथा वाक्य है, अष्टाध्यायी की रचना पाणिनि ने की है? मैथिली में अष्टाध्यायी का रचना आचार्य पाणिनि कयलनि। पंचमं वाक्यमस्ति, महर्षि पतंजलि कृतं महाभाष्यं संस्कृत व्याकरणस्य द्वितीयं ग्रंथमस्ति। पांचवा वाक्य है, दूसरा संस्कृत व्याकरण का ग्रंथ पतंजलि कृत महाभाष्य है? मैथिली में संस्कृत व्याकरण केर दोसर ग्रंथ पतंजलि कृत महाभाष्य थिक। धन्यवादाः। धन्यवादाः मुदितायै, वयमपि मुदिताः स्मः। प्रियाः बान्धवाः, सम्प्रति समागतो विद्यते कार्यक्रमस्य अवसानकालः। भवतां समेषां कार्यक्रमं प्रति प्रतिपुष्टिः अस्मान् प्रेरयति। तावत् स्वीय विचारं जिज्ञासां च संस्कृत साप्ताहिकी @gmail.com इत्यस्मिन् सम्पर्कस्थाने प्रेषयन्तु कृपया। आगामिने नवांके पुनर्मिलामः। तावत् शुभं मंगलं। नमो नमः।